దూరేణ హ్యవరం డాట్ అండర్నీత్ నహ్ యు హవ్ టు జాయిన్ నహ్ కలపాలి హ్యవరం కర్మ హ్యవరం కర్మ బుద్ధి బుద్ధియోగా ధనంజయ మహాప్రాణాస్ బోత్ టైమ్ స్ట్రెస్ ఒత్తి చెప్పాలి రెండు కూడా బుద్ధి मल्ली योगा धनंजय बुद्धि योगा धनंजय बुद्धि योगा धनंजय दूरेण ह्यवरं कर्म बुद्धि योगा धनंजय बुद्धौ अगेन ध महाप्राण स्ट्रेस टू डी दा दाकी धावत ओत्ति चपाली बुद्धौ शरण श लाइक शिवा शरणा मन विच्छा छा महाप्राणा तू चा चाकी छा चा वो तू अतिजपाली स्ट्रेस बुद्धाओ शरणा मन विच्छा शरणा मन विच्छा बुद्धाओ शरणा मन विच्छा कृपणा आव कृपा एंड विद द डॉट अंडरनीथ

Dure karma buddhi yogadhananjaya buddho sharanam krupanav phalahe tavaha. action performed with an expectation for reward is much inferior to action performed without any such expectation. those who perform actions for results are unwise. use your intelligence. ట్రీట్ ఆల్ రిజల్ట్స్ ద సేమ్ నిష్కామకర్మ కంటే కామ్యకర్మ చాలా అధమమైనది కనుక కామనలేని వాడవై సమత్వబుద్ధిని ఆశ్రయించు ఫలాలను కోరి కర్మలను చేయువారు మూర్ఖులుగా గుర్తించబడుతున్నారు दूरेणह्यवरम् कर्म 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 दूरेण ह्यवरम् कर्म बुद्धियोगाद्धनञ्जय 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 बुद्धियोगात् धनञ्जय बुद्धियोगात् धनञ्जय बुद्धियोगाद्धनञ्जय दूरेणह्यवरम् कर्म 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 बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ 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 बुद्धौ शरणमन्विच्छ

कृपणाः फलहेतवः तृपणाः फलहेतवः बुद्धौ शरणमन्विच्छ कृपणाः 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 फलहेतवः दूरेणह्यवरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः दूरेण ह्यवरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छणाः फलहेतवः दूरेणह्यवरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः दूरेण ह्यवरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः दूरेणह्यवरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः दूरेणह्यवरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छणाः फलहेतवः दूरेणह्यवरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः दूरेणह्यवरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः दूरेण ह्यवरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः दूरेण ह्यवरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः